श्री शनि सहस्रनाम स्तोत्रम विनियोगः। ओम अस्य श्री शनि सहस्रनाम स्तोत्र मंत्रस्य कश्यप ऋषिः अनुष्टुप छंदः शनैश्चरो देवता संबीजं नम शक्तिः मम कीलकं शनि प्रसादात् सिद्ध्यर्थे जपे विनियोगः। न्यासः शनिश्चराय अंगुष्ठाभ्यां नमः, मंदगतये तर्जनीभ्यां नमः, अधोक्षजाय मध्यमाभ्यां नमः, सौरये अनामिकाभ्यां नमः, शुष्कोदराय कनिष्ठिकाभ्यां नमः, छायात्मजाय करतलकरपृष्ठाभ्यां नमः, शनैश्चराय हृदयाय नमः, मंदगते शिरसे स्वाहा, अधोक्षजाय शिखायै वोसट्, सौरये कवचाय हुं, शुष्कोदराय नेत्रत्राय वोषट्, छायात्मजाय अस्त्राय फट्, भूर्भुवस्सुरवरोमिति दिग्बन्धः। ध्यानम्। चपासनो गृध्रधरस्तु नीलः, प्रत्यङ्मुखः काश्यपगोत्रजातः, सशूलचापेषु गदाधरो व्यात्, सौराष्ट्रदेशप्रभश्च शौरिः, नीलाम्बरो नीलवपुः किरीटी, गृध्रासनस्थो विकृताननश्च, केयूरहाराद्विभूषिताङ्ग, सदास्तु मे मन्दगतिः। ॐ अमिताभाष्यगहरः अशेषदुरितापः, अघोररूपोऽतिदीर्घकायो शेषभयानकः, अनन्तो अन्नदाता चाश्वत्थमूलजपिप्रियः, अतिसम्पत्प्रदो मोघः अत्यंस्तुत्या प्रकोपितः, अपराजितो अद्वितीयः अतितेजो अभयप्रदः, अष्टमस्तो जननिभः अखिलात्मार्कनन्दनः, अतिदारुण अक्षोभ्यः अप्सरोभिः प्रपूजितः, अभीष्टफलदोरिष्ट मथनो अमरपूजितः, अनुग्राह्यो अप्रमेय पराक्रमविभीषणः, असाध्ययोगो अखिल दोषघ्नः अपराकृतः, अप्रमेयोतिसुखदः अमराधिपूजितः, अवलोकात् सर्वनाशः अश्वत्थाम द्विरायुधः, अपराधसहिष्णुश्च अश्वत्थाम सुपूजितः, अनन्तपुण्यफलदो अतृप्तोतिबलोऽपि च, अवलोकात् सर्ववन्द्यः अक्षीणकरुणानिधिः, अविद्यामूलनाशश्च अक्षय्यफलदायकः, आनन्दपरिपूर्णश्च आयुष्कारक एव च, आश्रितेष्टार्थवरदः आधिव्याधिहरोऽपि च, आनन्दमय आनन्दकरो आयुधधारकः, आत्मचक्राधिकारी च आत्मस्तुत्यपरायणः, आयुष्करो आनुपूर्व्यः आतायत्तजगत्त्रयः, आत्मनामजपप्रीतः आत्माधिकफलप्रदः, आदित्यसम्भवो आर्तिर्भञ्जनो आत्मरक्षकः, आपदबान्धव आनन्द रूपो आयुः प्रदोऽपि च, आकर्णपूर्ण चापश्च आत्मोद्दिष्टद्विजप्रदः, आनुकूल्यो आत्मरूप प्रतिमादानसुप्रियः, आत्मारामो आदिदेवो आपन्नार्तिविनाशनः, इन्दिरार्चितपादश्च इन्द्रभोगफलप्रदः, इन्द्रदेवस्वरूपश्च इष्टेष्टवरदायकः, इष्टापूर्तिप्रदो इन्दुमतीष्टवरदायकः, इन्दिरारमणः प्रीतः इन्द्रवंशनृपार्चितः, इहामुत्रेष्टफलदः इन्दिरारमणार्चितः, इन्द्रियो ईश्वरप्रीतः ईषणात्रयवर्जितः, उमास्वरूप उद्बोध्यः उषना उत्सवप्रियः, उमादेव्यर्चनप्रीतः उच्चस्थोच्चफलप्रदः, उरुप्रकाशो उच्चस्थ योगदः उरुपराक्रमः, ऊर्ध्वलोकादिसञ्चारी ऊर्ध्वलोकादिनायकः, ऊर्जस्वी ऊनपादश्च ऋकाराक्षरपूजितः, ऋषिप्रोक्तपुराणज्ञः ऋषिभिः परिपूजितः, ऋग्वेदवन्द्यो ऋग्रूपी ऋजुमार्गप्रवर्तकः,
लुलितोद्धारको भूत भवपाशप्रभञ्जनः लूकाररूप को लब्ध धर्ममार्गप्रवर्तकः एकाधिपत्य साम्राज्य प्रदो ऐनोघनाशनः एकपाद्येक एकोन विंशतिमास भुक्तिदः एकोनविंशतिर्वर्ष दशो एणांक पूजितः ऐश्वर्यफलदो ऐन्द्र ऐरावत सुपूजितः ओंकार जप सुप्रीतः ओंकार परिपूजितः ओंकार बीजो औदार्य हस्तो औन्नत्यदायकः औदार्य गुण औदार्य शीलो औषधकारकः कर पंकज सन्नद्ध धनुश्च करुणानिधिः कालः कठिनश्चित्तश्च कालमेघसमप्रभः किरीटी कर्मकृत्कार यता कालसहोदरः कालाम्बरः काकवाहः कर्मठः काश्यपान्वयः कालचक्रप्रभेदी च कालरूपी च कारणः कार्यमूर्तिः कालभर्ताः किरीटमुकुटोज्ज्वलः कार्यकारणकालज्ञः काञ्चलाभरथान्वितः कालदष्ट्रक्रोधरूपः करालीकृष्णकेतनः कालात्मा कालकर्ताव कृतान्तः कृष्णगोप्रियः कालाग्निरुद्ररूपश्च काश्यपात्मजसम्भवः कृष्णवर्णहयश्चैव कृष्णगोक्षीरसुप्रियः कृष्णगोघृतसुप्रीतः कृष्णगोधधिसुप्रियः कृष्णगावैकचित्तश्च कृष्णगोदानसुप्रियः कृष्णगोदत्तहृदयः कृष्णगोरक्षणप्रियः कृष्णगोग्रासचित्तस्य सर्वपीडानिवारकः कृष्णगोदानशान्तस्य सर्वशान्तफलप्रदः कृष्णगोस्नानकामस्य गङ्गास्नानफलप्रदः कृष्णगोरक्षणसद्दु सर्वाभीष्टफलप्रदः कृष्णगावप्रियश्चैव कपिलापद्युषुप्रियः कपिलाक्षीरपानस्य सोमपानफलप्रदः कपिलादानसुप्रीतः कपिलाज्यहुतप्रियः कृष्णस्य कृत्तिकान्तस्थः कृष्णगोवत्ससुप्रियः कृष्णमाल्याम्बरधरः कृष्णवर्णतनूरुहः कृष्णकेतुः कृष्णदेहः कृष्णाम्बरप्रियः क्रूरचेष्टः क्रूरभाव क्रूरदष्ट्रः कुरूपी च कमलापतिसंक्षेभ्यः कमलो वपूजितः कामितार्थप्रदः कामधेनु पूजनस्सुप्रियः कामधेनुसमाराध्यः कृपायुषविवर्धनः कामधेनु वैकचित्तश्च कृपराजसुपूजितः कामदोग्धा च क्रुद्धश्च कुरुवंशसुपूजितः कृष्णाङ्गमहिषीदोग्धा कृष्णेन कृतपूजनः कृष्णाङ्गमहिषीदानप्रियः कोणस्थ एव च कृष्णाङ्गमहिषीदानलोलुपः कामपूजितः क्रूरावलोकनात् सर्वनाशः कृष्णाङ्गदप्रियः खद्योतः खण्डनः खङ्गधरः खेचरपूजितः खरान्सुत्तनयश्चैव खगानां प्रतिवाहनः गोसेवासक्तहृदयः गोचरस्थानदोषहृत् गृहराश्याधिपस्यैव गृहराजमहाबलः गृध्रिवाहो गृहपतिः गोचरो गानलोलुपः घोरो घर्मो घनतमो धर्मी घनकृपान्वितः घननीलाम्बरधरो डादिवर्णसुसंज्ञितः चक्रवर्तिसमाराध्यः चन्द्रमत्या समर्चितः चन्द्रमत्यार्तिहारी च चराचरसुखप्रदः चतुर्भुजश्चापहस्तः चराचरहितप्रतः छायापुत्रः छत्रधरः छायादेवी सुतस्तथा जयप्रदो जगन्नीलो जपतां सर्वसिद्धिदः जपविध्वस्तविमुखो जम्भारी परिपूजितः जम्भारिवन्दो जयदो जगज्जनमनोहरः जगत्प्रकुपितो जगत्त्राणपरायणः जयो जयप्रदश्चैव जगदानन्दकारकः ज्योतिश्च ज्योतिषां श्रेष्ठो ज्योतिषशास्त्रप्रवर्तकः झर्झरीकृतदेहश्च झल्लरीवाद्यसुप्रियः ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः ज्ञानप्रबोधकश्चैव ज्ञानदृष्ट्यावलोकितः टङ्किताखिललोकस्य टङ्कितेन स्मरोरभिः टङ्कारकारकश्चैव टिङ्कृतो टाम्भदप्रियः ठकारमय सर्वस्व ठकारकृतपूजितः डक्कावाद्यप्रीतिकरः डमडुमरुकप्रियः डम्भरप्रभवो डम्भः
डक्कानादप्रियङ्करः डाकिनी शाकिनीभूत सर्वोपद्रवकारकः डाकिनी शाकिनीभूत सर्वोपद्रवनाशकः ढकाररूपो ढाम्बिको णकारज सुप्रियः णकारमय मंत्रार्थः णकारैकशिरोमणिः णकारवचनानन्दः णकारकरुणामयः णकारमयः सर्वस्वः णकारैकपरायणः तर्जनी घृतमुद्रश्च तपसां फलदायकः त्रिविक्रममनुश्चैव त्रयीमयवपुर्धरः तपस्वी तपसा दग्ध देहः ताम्राधरस्तथा त्रिकाल वेदितव्यश्च त्रिकालमतितोषितः तुलोच्चयः त्रासकरः तिलतैलप्रियस्तथा तैलान्नसन्तुष्टमनाः तिलदानप्रियस्तथा। श्रीशनिसहस्रनामस्तोत्रं विनियोगः। ॐ अस्य श्रीशनिसहस्रनामस्तोत्रमन्त्रस्य कश्यप ऋषिः अनुष्टुप् शनैश्चरो देवता शंबीजं नम शक्तिः मम कीलकं शनिप्रसादात् सिद्ध्यर्थे जपे विनियोगः। न्यासः शनिश्चराय अंगुष्ठाभ्यां नमः मंदगतये तर्जनीभ्यां नमः अधोक्षजाय मध्यमाभ्यां नमः सौरये अनामिकाभ्यां नमः शुष्कोदराय कनिष्ठिकाभ्यां नमः छायात्मजाय करतलकरपृष्ठाभ्यां नमः शनैश्चराय हृदयाय नमः मंदगते शिरसे स्वाहा अधोक्षजाय शिखायै वोसट् सौरये कवचाय हुं शुष्कोदराय नेत्रत्राय वोषट् छायात्मजाय अस्त्राय फट् भूर्भुवस्सुरवरोमिति दिग्बन्धः। ध्यानम् चपासनो गृध्रधरस्तु नीलः प्रत्यङ्मुखः काश्यपगोत्रजातः सशूलचापेषु गदाधरो व्यात् सौराष्ट्रदेशप्रभश्च शौरिः नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च केयूरहाराद्दिविभूषिताङ्ग सदास्तु मे मन्दगतिः। ॐ अमिताभाष्यगहरः अशेषदुरितापः अघोररूपोऽतिदीर्घकायो शेषभयानकः अनन्तो अन्नदाता चाश्वत्थमूलजपिप्रियः अतिसम्पत्प्रदो मोघः अत्यंस्तुत्या प्रकोपितः अपराजितो अद्वितीयः अतितेजो अभयप्रदः अष्टमस्तो जननिभः अखिलात्मार्कनन्दनः अतिदारुण अक्षोभ्यः अप्सरोभिः प्रपूजितः अभीष्टफलदोरिष्ट मथनो अमरपूजितः अनुग्राह्यो अप्रमेय पराक्रमविभीषणः असाध्ययोगो अखिल दोषघ्नः अपराकृतः अप्रमेयोतिसुखदः अमराधिपूजितः अवलोकात् सर्वनाशः अश्वत्थाम द्विरायुधः अपराधसहिष्णुश्च अश्वत्थाम सुपूजितः अनन्तपुण्यफलदो अतृप्तोतिबलोऽपि च अवलोकात् सर्ववन्द्यः अक्षीणकरुणानिधिः अविद्यामूलनाशश्च अक्षय्यफलदायकः आनन्दपरिपूर्णश्च आयुष्कारक एव च आश्रितेष्टार्थवरदः आधिव्याधिहरोऽपि च आनन्दमय आनन्दकरो आयुधधारकः आत्मचक्राधिकारी च आत्मस्तुत्यपरायणः आयुष्करो आनुपूर्व्यः आतायत्तजगत्त्रयः आत्मनामजपप्रीतः आत्माधिकफलप्रदः आदित्यसंभवो आर्तिर्भञ्जनो आत्मरक्षकः आपदबान्धव आनन्द रूपो आयुः प्रदोऽपि च आकर्णपूर्ण चापश्च आत्मोद्दिष्टद्विजप्रदः आनुकूल्यो आत्मरूप प्रतिमादानसुप्रियः आत्मारामो आदिदेवो आपन्नार्तिविनाशनः इन्दिरार्चितपादश्च
इन्द्रभोगफलप्रदः इन्द्रदेवस्वरूपश्च इष्टेष्टवरदायकः इष्टापूर्तिप्रदो इन्दुमतीष्टवरदायकः इन्दिरारमणः प्रीतः इन्द्रवंशनृपार्चितः इहामुत्रेष्टफलदः इन्दिरारमणार्चितः इन्द्रियो ईश्वरप्रीतः ईषणात्रयवर्जितः उमास्वरूप उद्बोध्यः उषणा उत्सवप्रियः उमादेव्यर्चनप्रीतः उच्चस्थोच्चफलप्रदः उरुप्रकाशो उच्चस्थ योगदः उरुपराक्रमः ऊर्ध्वलोकादिसञ्चारी ऊर्ध्वलोकादिनायकः ऊर्जस्वी ऊनपादश्च ऋकाराक्षरपूजितः ऋषिप्रोक्तपुराणज्ञः ऋषिभिः परिपूजितः ऋग्वेदवन्द्यो ऋग्रूपी ऋजुमार्गप्रवर्तकः लुलितोद्धारको भूत भवपाशप्रभञ्जनः लूकाररूप को लब्ध धर्ममार्गप्रवर्तकः एकाधिपत्यसाम्राज्यप्रदो ऐनोघनाशनः एकपाद्येक एकोनविंशतिमासभुक्तिदः एकोनविंशतिर्वर्ष दशो एणाङ्कपूजितः ऐश्वर्यफलदो ऐन्द्र ऐरावत सुपूजितः ओङ्कारजप सुप्रीतः ओङ्कारपरिपूजितः ओङ्कारबीजो औदार्य हस्तो औन्नत्यदायकः औदार्यगुण औदार्य शीलो औषधकारकः करपङ्कज सन्नद्ध धनुश्च करुणानिधिः कालः कठिनश्चित्तश्च कालमेघसमप्रभः किरीटी कर्मकृत्कार यता कालसहोदरः कालाम्बरः काकवाहः कर्मठः काश्यपान्वयः कालचक्रप्रभेदी च कालरूपी च कारणः कार्यमूर्तिः कालभर्ताः किरीटमुकुटोज्ज्वलः कार्यकारणकालज्ञः काञ्चलाभरथान्वितः कालदष्ट्रक्रोधरूपः करालीकृष्णकेतनः कालात्मा कालकर्ताव कृतान्तः कृष्णगोप्रियः कालाग्निरुद्ररूपश्च काश्यपात्मजसम्भवः कृष्णवर्णहयश्चैव कृष्णगोक्षीरसुप्रियः कृष्णगोघृतसुप्रीतः कृष्णगोधधिसुप्रियः कृष्णगावैकचित्तश्च कृष्णगोदानसुप्रियः कृष्णगोदत्तहृदयः कृष्णगोरक्षणप्रियः कृष्णगोग्रासचित्तस्य सर्वपीडानिवारकः कृष्णगोदानशान्तस्य सर्वशान्तफलप्रदः कृष्णगोस्नानकामस्य गङ्गास्नानफलप्रदः कृष्णगोरक्षणसद्दु सर्वाभीष्टफलप्रदः कृष्णगावप्रियश्चैव कपिलापद्युषुप्रियः कपिलाक्षीरपानस्य सोमपानफलप्रदः कपिलादानसुप्रीतः कपिलाज्यहुतप्रियः कृष्णस्य कृत्तिकान्तस्थः कृष्णगोवत्ससुप्रियः कृष्णमाल्याम्बरधरः कृष्णवर्णतनूरुहः कृष्णकेतुः कृष्णदेहः कृष्णाम्बरप्रियः क्रूरचेष्टः क्रूरभाव क्रूरदष्ट्रः कुरूपी च कमलापतिसंक्षेभ्यः कमलो वपूजितः कामितार्थप्रदः कामधेनु पूजनस्सुप्रियः कामधेनुसमाराध्यः कृपायुषविवर्धनः कामधेनु वैकचित्तश्च कृपराजसुपूजितः कामदोग्धा च क्रुद्धश्च कुरुवंशसुपूजितः कृष्णाङ्गमहिषीदोग्धा कृष्णेन कृतपूजनः कृष्णाङ्गमहिषीदानप्रियः कोणस्थ एव च कृष्णाङ्गमहिषीदानलोलुपः कामपूजितः क्रूरावलोकनात् सर्वनाशः कृष्णाङ्गदप्रियः खद्योतः खण्डनः खङ्गधरः खेचरपूजितः खरान्सुक्तनयश्चैव खगानां पतिवाहनः गोसेवासक्तहृदयः गोचरस्थानदोषहृत् गृहराश्याधिपस्यैव गृहराजमहाबलः गृध्रिवाहो गृहपतिः गोचरो गानलोलुपः घोरो घर्मो घनतमो धर्मी घनकृपान्वितः घननीलाम्बरधरो डादिवर्णसुसंज्ञितः चक्रवर्तिसमाराध्यः चन्द्रमत्या समर्चितः चन्द्रमत्यार्तिहारी च चराचरसुखप्रदः चतुर्भुजश्चापहस्तः चराचरहितप्रतः छायापुत्रः छत्रधरः छायादेवी सुतस्तथा
जयप्रदो जगन्नीलो जपतां सर्वसिद्धिदः जपविध्वस्तविमुखो जम्भारी परिपूजितः जम्भारिवन्दो जयदो जगज्जनमनोहरः जगत्प्रकुपितो जगत्त्राणपरायणः जयो जयप्रदश्चैव जगदानन्दकारकः ज्योतिश्च ज्योतिषां श्रेष्ठो ज्योतिषशास्त्रप्रवर्तकः झर्झरीकृतदेहश्च झल्लरीवाद्यसुप्रियः ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः ज्ञानप्रबोधकश्चैव ज्ञानदृष्ट्यावलोकितः टङ्किताखिललोकस्य टङ्कितेन स्मरोरभिः टङ्कारकारकश्चैव टिङ्कृतो टाम्भदप्रियः ठकारमय सर्वस्व ठकारकृतपूजितः डक्कावाद्यप्रीतिकरः डमडुमरुकप्रियः डम्भरप्रभवो डम्भः डक्कानादप्रियङ्करः डाकिनी शाकिनीभूत सर्वोपद्रवकारकः डाकिनी शाकिनीभूत सर्वोपद्रवनाशकः ढकाररूपो ढाम्बिको णकारज सुप्रियः णकारमय मंत्रार्थः णकारैकशिरोमणिः णकारवचनानन्दः णकारकरुणामयः णकारमयः सर्वस्वः णकारैकपरायणः तर्जनी घृतमुद्रश्च तपसां फलदायकः त्रिविक्रममनुश्चैव त्रयीमयवपुर्धरः तपस्वी तपसा दग्ध देहः ताम्राधरस्तथा त्रिकाल वेदितव्यश्च त्रिकालमतितोषितः तुलोच्चयः त्रासकरः तिलतैलप्रियस्तथा तैलान्नसन्तुष्टमनाः तिलदानप्रियस्तथा। श्रीशनिसहस्रनामस्तोत्रं विनियोगः। ॐ अस्य श्रीशनिसहस्रनामस्तोत्रमन्त्रस्य कश्यप ऋषिः अनुष्टुप्छन्दः शनैश्चरो देवता शङ्बीजं नम शक्तिः मम कीलकं शनिप्रसादात् सिद्ध्यर्थे जपे विनियोगः। न्यासः शनिश्चराय अंगुष्ठाभ्यां नमः मंदगतये तर्जनीभ्यां नमः अधोक्षजाय मध्यमाभ्यां नमः सौरये अनामिकाभ्यां नमः शुष्कोदराय कनिष्ठिकाभ्यां नमः छायात्मजाय करतलकरपृष्ठाभ्यां नमः शनैश्चराय हृदयाय नमः मंदगते शिरसे स्वाहा अधोक्षजाय शिखायै वोसट् सौरये कवचाय हुं शुष्कोदराय नेत्रत्राय वोषट् छायात्मजाय अस्त्राय फट् भूर्भुवस्सुरवरोमिति दिग्बन्धः। ध्यानम् चपासनो गृध्रधरस्तु नीलः प्रत्यङ्मुखः काश्यपगोत्रजातः सशूलचापेषु गदाधरो व्यात् सौराष्ट्रदेशप्रभश्च शौरिः नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च केयूरहाराद्दिविभूषिताङ्ग सदास्तु मे मन्दगतिः। ॐ अमिताभाष्यगहरः अशेषदुरितापः अघोररूपोऽतिदीर्घकायो शेषभयानकः अनन्तो अन्नदाता चाश्वत्थमूलजपिप्रियः अतिसम्पत्प्रदो मोघः अत्यंस्तुत्या प्रकोपितः अपराजितो अद्वितीयः अतितेजो अभयप्रदः अष्टमस्तो जननिभः अखिलात्मार्कनन्दनः अतिदारुण अक्षोभ्यः अप्सरोभिः प्रपूजितः अभीष्टफलदोरिष्ट मथनो अमरपूजितः अनुग्राह्यो अप्रमेय पराक्रमविभीषणः असाध्ययोगो अखिल दोषघ्नः अपराकृतः अप्रमेयोतिसुखदः अमराधिपूजितः अवलोकात् सर्वनाशः अश्वत्थाम द्विरायुधः अपराधसहिष्णुश्च अश्वत्थाम सुपूजितः अनन्तपुण्यफलदो अतृप्तोतिबलोऽपि च अवलोकात् सर्ववन्द्यः अक्षीणकरुणानिधिः अविद्यामूलनाशश्च अक्षय्यफलदायकः
आनन्दपरिपूर्णश्च आयुष्कारक एव च आश्रितेष्टार्थवरदः आधिव्याधिहरोऽपि च आनन्दमय आनन्दकरो आयुधधारकः आत्मचक्राधिकारी च आत्मस्तुत्यपरायणः आयुष्करो आनुपूर्व्यः आतायत्तजगत्त्रयः आत्मनामजपप्रीतः आत्माधिकफलप्रदः आदित्यसम्भवो आर्तिर्भञ्जनो आत्मरक्षकः आपदबान्धव आनन्द रूपो आयुः प्रदोऽपि च आकर्णपूर्ण चापश्च आत्मोद्दिष्टद्विजप्रदः आनुकूल्यो आत्मरूप प्रतिमादानसुप्रियः आत्मारामो आदिदेवो आपन्नार्तिविनाशनः इन्दिरार्चितपादश्च इन्द्रभोगफलप्रदः इन्द्रदेवस्वरूपश्च इष्टेष्टवरदायकः इष्टापूर्तिप्रदो इन्दुमतीष्टवरदायकः इन्दिरारमणः प्रीतः इन्द्रवंशनृपार्चितः इहामुत्रेष्टफलदः इन्दिरारमणार्चितः इन्द्रियो ईश्वरप्रीतः ईषणात्रयवर्जितः उमास्वरूप उद्बोध्यः उषणा उत्सवप्रियः उमादेव्यर्चनप्रीतः उच्चस्थोच्चफलप्रदः उरुप्रकाशो उच्चस्थ योगदः उरुपराक्रमः ऊर्ध्वलोकादिसञ्चारी ऊर्ध्वलोकादिनायकः ऊर्जस्वी ऊनपादश्च ऋकाराक्षरपूजितः ऋषिप्रोक्तपुराणज्ञः ऋषिभिः परिपूजितः ऋग्वेदवन्द्यो ऋग्रूपी ऋजुमार्गप्रवर्तकः लुलितोद्धारको भूत भवपाशप्रभञ्जनः लूकाररूप कोलब्धः धर्ममार्गप्रवर्तकः एकाधिपत्यसाम्राज्यप्रदो ऐनोघनाशनः एकपाद्येक एकोनविंशतिमासभुक्तिदः एकोनविंशतिर्वर्ष दशो एणाङ्कपूजितः ऐश्वर्यफलदो ऐन्द्र ऐरावतसुपूजितः ओङ्कारजपसुप्रीतः ओङ्कारपरिपूजितः ओङ्कारबीजो औदार्य हस्तो औन्नत्यदायकः औदार्यगुण औदार्य शीलो औषधकारकः करपङ्कज सन्नद्ध धनुश्च करुणानिधिः कालः कठिनश्चित्तश्च कालमेघसमप्रभः किरीटी कर्मकृत्कार यता कालसहोदरः कालाम्बरः काकवाहः कर्मठः काश्यपान्वयः कालचक्रप्रभेदी च कालरूपी च कारणः कार्यमूर्तिः कालभर्ताः किरीटमुकुटोज्ज्वलः कार्यकारणकालज्ञः काञ्चलाभरथान्वितः कालदष्ट्रक्रोधरूपः करालीकृष्णकेतनः कालात्मा कालकर्ताव कृतान्तः कृष्णगोप्रियः कालाग्निरुद्ररूपश्च काश्यपात्मजसम्भवः कृष्णवर्णहयश्चैव कृष्णगोक्षीरसुप्रियः कृष्णगोघृतसुप्रीतः कृष्णगोधधिसुप्रियः कृष्णगावैकचित्तश्च कृष्णगोदानसुप्रियः कृष्णगोदत्तहृदयः कृष्णगोरक्षणप्रियः कृष्णगोग्रासचित्तस्य सर्वपीडानिवारकः कृष्णगोदानशान्तस्य सर्वशान्तफलप्रदः कृष्णगोस्नानकामस्य गङ्गास्नानफलप्रदः कृष्णगोरक्षणसद्दु सर्वाभीष्टफलप्रदः कृष्णगावप्रियश्चैव कपिलापद्युषुप्रियः कपिलाक्षीरपानस्य सोमपानफलप्रदः कपिलादानसुप्रीतः कपिलाज्यहुतप्रियः कृष्णस्य कृत्तिकान्तस्थः कृष्णगोवत्ससुप्रियः कृष्णमाल्याम्बरधरः कृष्णवर्णतनूरुहः कृष्णकेतुः कृष्णदेहः कृष्णाम्बरप्रियः क्रूरचेष्टः क्रूरभावः क्रूरदष्ट्रः कुरूपि च कमलापतिसंक्षेभ्यः कमलो वपूजितः कामितार्थप्रदः कामधेनु पूजनस्सुप्रियः कामधेनुसमाराध्यः कृपायुषविवर्धनः कामधेनु वैकचित्तश्च कृपराजसुपूजितः कामदोग्धा च क्रुद्धश्च कुरुवंशसुपूजितः
कृष्णाङ्गमहिषीदोग्धा कृष्णेन कृतपूजनः कृष्णाङ्गमहिषीदानप्रियः कोणस्थ एव च कृष्णाङ्गमहिषीदानलोलुपः कामपूजितः क्रूरावलोकनात् सर्वनाशः कृष्णाङ्गदप्रियः खद्योतः खण्डनः खङ्गधरः खेचरपूजितः खरान्सुत्तनयश्चैव खगानां पतिवाहनः गोसेवासक्तहृदयः गोचरस्थानदोषहृत् गृहराश्याधिपस्यैव गृहराजमहाबलः गृध्रिवाहो गृहपतिः गोचरो गानलोलुपः घोरो घर्मो घनतमो धर्मी घनकृपान्वितः घननीलाम्बरधरो डादिवर्णसुसंज्ञितः चक्रवर्तिसमाराध्यः चन्द्रमत्या समर्चितः चन्द्रमत्यार्तिहारी च चराचरसुखप्रदः चतुर्भुजश्चापहस्तः चराचरहितप्रतः छायापुत्रः छत्रधरः छायादेवी सुतस्तथा जयप्रदो जगन्नीलो जपतां सर्वसिद्धिदः जपविध्वस्तविमुखो जम्भारी परिपूजितः जम्भारिवन्दो जयदो जगज्जनमनोहरः जगत्प्रकुपितो जगत्त्राणपरायणः जयो जयप्रदश्चैव जगदानन्दकारकः ज्योतिश्च ज्योतिषां श्रेष्ठो ज्योतिषशास्त्रप्रवर्तकः झर्झरीकृतदेहश्च झल्लरीवाद्यसुप्रियः ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः ज्ञानप्रबोधकश्चैव ज्ञानदृष्ट्यावलोकितः टङ्किताखिललोकस्य टङ्कितेन स्मरोरभिः टङ्कारकारकश्चैव टिङ्कृतो टाम्भदप्रियः ठकारमय सर्वस्वः ठकारकृतपूजितः डक्कावाद्यप्रीतिकरः डमडुमरुकप्रियः डम्भरप्रभवो डम्भः डक्कानादप्रियङ्करः डाकिनी शाकिनीभूत सर्वोपद्रवकारकः डाकिनी शाकिनीभूत सर्वोपद्रवनाशकः ढकाररूपो ढाम्बिको णकारज सुप्रियः णकारमय मंत्रार्थः णकारैकशिरोमणिः णकारवचनानन्दः णकारकरुणामयः णकारमयः सर्वस्वः णकारैकपरायणः तर्जनी घृतमुद्रश्च तपसां फलदायकः त्रिविक्रममनुश्चैव त्रयीमयवपुर्धरः तपस्वी तपसा दग्ध देहः ताम्राधरस्तथा त्रिकाल वेदितव्यश्च त्रिकालमतितोषितः तुलोच्चयः त्रासकरः तिलतैलप्रियस्तथा तैलान्नसन्तुष्टमनाः तिलदानप्रियस्तथा। श्रीशनिसहस्रनामस्तोत्रं विनियोगः। ॐ अस्य श्रीशनिसहस्रनामस्तोत्रमन्त्रस्य कश्यपऋषिः अनुष्टुप्छन्दः शनैश्चरो देवता शङ्बीजं नम शक्तिः मम कीलकं शनिप्रसादात् सिद्ध्यर्थे जपे विनियोगः। न्यासः शनिश्चराय अंगुष्ठाभ्यां नमः मंदगतये तर्जनीभ्यां नमः अधोक्षजाय मध्यमाभ्यां नमः सौरये अनामिकाभ्यां नमः शुष्कोदराय कनिष्ठिकाभ्यां नमः छायात्मजाय करतलकरपृष्ठाभ्यां नमः शनैश्चराय हृदयाय नमः मंदगते शिरसे स्वाहा अधोक्षजाय शिखायै वोसट् सौरये कवचाय हुं शुष्कोदराय नेत्रत्राय वोषट् छायात्मजाय अस्त्राय फट् भूर्भुवस्सुरवरोमिति दिग्बन्धः। ध्यानम्। चपासनो गृध्रधरस्तु नीलः प्रत्यङ्मुखः काश्यपगोत्रजातः सशूलचापेषु गदाधरो व्यात् सौराष्ट्रदेशप्रभश्च शौरिः नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च केयूरहाराद्दिविभूषिताङ्ग सदास्तु मे मन्दगतिः। ॐ अमिताभाष्यगहरः अशेषदुरितापः अघोररूपोऽतिदीर्घकायो शेषभयानकः अनन्तो अन्नदाता
चाश्वत्थमूलजपप्रियः अतिसम्पत्प्रदो मोघः अत्यंस्तुत्या प्रकोपितः अपराजितो अद्वितीयः अतितेजो अभयप्रदः अष्टमस्तो जननिभः अखिलात्मार्कनन्दनः अतिदारुण अक्षोभ्यः अप्सरोभिः प्रपूजितः अभीष्टफलदोरिष्ट मथनो अमरपूजितः अनुग्राह्यो अप्रमेय पराक्रमविभीषणः असाध्ययोगो अखिल दोषघ्नः अपराकृतः अप्रमेयोतिसुखदः अमराधिपूजितः अवलोकात् सर्वनाशः अश्वत्थाम द्विरायुधः अपराधसहिष्णुश्च अश्वत्थाम सुपूजितः अनन्तपुण्यफलदो अतृप्तोतिबलोऽपि च अवलोकात् सर्ववन्द्यः अक्षीणकरुणानिधिः अविद्यामूलनाशश्च अक्षय्यफलदायकः आनन्दपरिपूर्णश्च आयुष्कारक एव च आश्रितेष्टार्थवरदः आधिव्याधिहरोऽपि च आनन्दमय आनन्दकरो आयुधधारकः आत्मचक्राधिकारी च आत्मस्तुत्यपरायणः आयुष्करो आनुपूर्व्यः आतायत्तजगत्त्रयः आत्मनामजपप्रीतः आत्माधिकफलप्रदः आदित्यसम्भवो आर्तिर्भञ्जनो आत्मरक्षकः आपदबान्धव आनन्द रूपो आयुः प्रदोऽपि च आकर्णपूर्ण चापश्च आत्मोद्दिष्टद्विजप्रदः आनुकूल्यो आत्मरूप प्रतिमादानसुप्रियः आत्मारामो आदिदेवो आपन्नार्तिविनाशनः इन्दिरार्चितपादश्च इन्द्रभोगफलप्रदः इन्द्रदेवस्वरूपश्च इष्टेष्टवरदायकः इष्टापूर्तिप्रदो इन्दुमतीष्टवरदायकः इन्दिरारमणः प्रीतः इन्द्रवंशनृपार्चितः इहामुत्रेष्टफलदः इन्दिरारमणार्चितः इन्द्रियो ईश्वरप्रीतः ईषणात्रयवर्जितः उमास्वरूप उद्बोध्यः उषना उत्सवप्रियः उमादेव्यर्चनप्रीतः उच्चस्थोच्चफलप्रदः उरुप्रकाशो उच्चस्थ योगदः उरुपराक्रमः ऊर्ध्वलोकादिसञ्चारी ऊर्ध्वलोकादिनायकः ऊर्जस्वी ऊनपादश्च ऋकाराक्षरपूजितः ऋषिप्रोक्तपुराणज्ञः ऋषिभिः परिपूजितः ऋग्वेदवन्द्यो ऋग्रूपी ऋजुमार्गप्रवर्तकः लुलितोद्धारको भूत भवपाशप्रभञ्जनः लूकाररूप कोलब्ध धर्ममार्गप्रवर्तकः एकाधिपत्यसाम्राज्यप्रदो ऐनोघनाशनः एकपाद्येक एकोनविंशतिमासभुक्तिदः एकोनविंशतिर्वर्ष दशो एणाङ्कपूजितः ऐश्वर्यफलदो ऐन्द्र ऐरावत सुपूजितः ओङ्कारजपसुप्रीतः ओङ्कारपरिपूजितः ओङ्कारबीजो औदार्य हस्तो औन्नत्यदायकः औदार्यगुण औदार्य शीलो औषधकारकः करपङ्कज सन्नद्ध धनुश्च करुणानिधिः कालः कठिनश्चित्तश्च कालमेघसमप्रभः किरीटी कर्मकृत्कार यता कालसहोदरः कालाम्बरः काकवाहः कर्मठः काश्यपान्वयः कालचक्रप्रभेदी च कालरूपी च कारणः कार्यमूर्तिः कालभर्ताः किरीटमुकुटोज्ज्वलः कार्यकारणकालज्ञः काञ्चलाभरथान्वितः कालदष्ट्रक्रोधरूपः करालीकृष्णकेतनः कालात्मा कालकर्ताव कृतान्तः कृष्णगोप्रियः कालाग्निरुद्ररूपश्च काश्यपात्मजसम्भवः कृष्णवर्णहयश्चैव कृष्णगोक्षीरसुप्रियः कृष्णगोघृतसुप्रीतः कृष्णगोधधिसुप्रियः कृष्णगावैकचित्तश्च कृष्णगोदानसुप्रियः कृष्णगोदत्तहृदयः कृष्णगोरक्षणप्रियः कृष्णगोग्रासचित्तस्य सर्वपीडानिवारकः कृष्णगोदानशान्तस्य सर्वशान्तफलप्रदः
कृष्णगोस्नानकामस्य गङ्गास्नानफलप्रदः कृष्णगोरक्षणस्सद्दु सर्वाभीष्टफलप्रदः कृष्णगावप्रियश्चैव कपिलापद्युषुप्रियः कपिलाक्षीरपानस्य सोमपानफलप्रदः कपिलादानसुप्रीतः कपिलाज्यहुतप्रियः कृष्णस्य कृत्तिकान्तस्थः कृष्णगोवत्ससुप्रियः कृष्णमाल्याम्बरधरः कृष्णवर्णतनूरुहः कृष्णकेतुः कृष्णदेहः कृष्णाम्बरप्रियः क्रूरचेष्टः क्रूरभावः क्रूरदष्ट्रः कुरूपि च कमलापतिसंक्षेभ्यः कमलो वपूजितः कामितार्थप्रदः कामधेनुपूजनस्सुप्रियः कामधेनुसमाराध्यः कृपायुषविवर्धनः कामधेनु वैकचित्तश्च कृपराजसुपूजितः कामदोग्धा च क्रुद्धश्च कुरुवंशसुपूजितः कृष्णाङ्गमहिषीदोग्धा कृष्णेन कृतपूजनः कृष्णाङ्गमहिषीदानप्रियः कोणस्थ एव च कृष्णाङ्गमहिषीदानलोलुपः कामपूजितः क्रूरावलोकनात् सर्वनाशः कृष्णाङ्गदप्रियः खद्योतः खण्डनः खङ्गधरः खेचरपूजितः खरान्सुक्तनयश्चैव खगानां प्रतिवाहनः गोसेवासक्तहृदयः गोचरस्थानदोषहृत् गृहराश्याधिपस्यैव गृहराजमहाबलः गृध्रिवाहो गृहपतिः गोचरो गानलोलुपः घोरो घर्मो घनतमो धर्मी घनकृपान्वितः घननीलाम्बरधरो डादिवर्णसुसंज्ञितः चक्रवर्तिसमाराध्यः चन्द्रमत्या समर्चितः चन्द्रमत्यार्तिहारी च चराचरसुखप्रदः चतुर्भुजश्चापहस्तः चराचरहितप्रतः छायापुत्रः छत्रधरः छायादेवी सुतस्तथा जयप्रदो जगन्नीलो जपतां सर्वसिद्धिदः जपविध्वस्तविमुखो जम्भारी परिपूजितः जम्भारिवन्दो जयदो जगज्जनमनोहरः जगत्प्रकुपितो जगत्त्राणपरायणः जयो जयप्रदश्चैव जगदानन्दकारकः ज्योतिश्च ज्योतिषां श्रेष्ठो ज्योतिषशास्त्रप्रवर्तकः झर्झरीकृतदेहश्च झल्लरीवाद्यसुप्रियः ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः ज्ञानप्रबोधकश्चैव ज्ञानदृष्ट्यावलोकितः टङ्किताखिललोकस्य टङ्कितेन स्मरोरभिः टङ्कारकारकश्चैव टिङ्कृतो टाम्भदप्रियः ठकारमय सर्वस्सः ठकारकृतपूजितः डक्कावाद्यप्रीतिकरः डमडुमरुकप्रियः डम्भरप्रभवो डम्भः डक्कानादप्रियङ्करः डाकिनीशाकिनीभूत सर्वोपद्रवकारकः डाकिनीशाकिनीभूत सर्वोपद्रवनाशकः ढकाररूपो ढाम्बिको णकारजप सुप्रियः णकारमय मंत्रार्थः णकारैकशिरोमणिः णकारवचनानन्दः णकारकरुणामयः णकारमय सर्वस्वः णकारैकपरायणः तर्जनी घृतमुद्रश्च तपसां फलदायकः त्रिविक्रममनुश्चैव त्रयीमयवपुर्धरः तपस्वी तपसा दग्ध देहः ताम्राधरस्तथा त्रिकाल वेदितव्यश्च त्रिकालमतितोषितः तुलोच्चयः त्रासकरः तिलतैलप्रियस्तथा तैलान्नसन्तुष्टमनाः तिलदानप्रियस्तथा श्रीशनिसहस्रनामस्तोत्रं विनियोगः। ॐ अस्य श्रीशनिसहस्रनामस्तोत्रमन्त्रस्य कश्यपऋषिः अनुष्टुप्छन्दः शनैश्चरो देवता शङ्बीजं नं शक्तिः मम कीलकं शनिप्रसादात् सिद्ध्यर्थे जपे विनियोगः। न्यासः शनिश्चराय अंगुष्ठाभ्यां नमः मंदगतये तर्जनीभ्यां नमः अधोक्षजाय मध्यमाभ्यां नमः सौरये अनामिकाभ्यां नमः शुष्कोदराय कनिष्ठिकाभ्यां नमः
छायात्मजाय करतलकरपृष्ठाभ्यां नमः। शनैश्चराय हृदयाय नमः। मंदगते शिरसे स्वाहा। अधोक्षजाय शिखायै वोसट्। शौर्ये कवचाय हुं। शुष्कोदराय नेत्रत्राय वोषट्। छायात्मजाय अस्त्राय फट्। भूर्भुवस्सुरवरोमिति दिग्बन्धः। ध्यानम्। चपासनो गृध्रधरस्तु नीलः। प्रत्यङ्मुखः काश्यपगोत्रजातः। सशूलचापेषु गदाधरो व्यात्। सौराष्ट्रदेशप्रभश्च शौरिः। नीलाम्बरो नीलवपुः किरीटी। गृध्रासनस्थो विकृताननश्च। केयूरहाराद्दिविभूषिताङ्ग। सदास्तु मे मन्दगतिः। ॐ अमिताभाष्यगहरः अशेषदुरितापः। अघोररूपोऽतिदीर्घकायो शेषभयानकः। अनन्तो अन्नदाता चाश्वत्थमूलजपप्रियः। अतिसम्पत्प्रदो मोघः अत्यंस्तुत्या प्रकोपितः। अपराजितो अद्वितीयः अतितेजो अभयप्रदः। अष्टमस्तो जननिभः अखिलात्मार्कनन्दनः। अतिदारुण अक्षोभ्यः अप्सरोभिः प्रपूजितः। अभीष्टफलदोरिष्ट मथनो अमरपूजितः। अनुग्राह्यो अप्रमेय पराक्रमविभीषणः। असाध्ययोगो अखिल दोषघ्नः अपराकृतः। अप्रमेयोऽतिसुखदः अमराधिपूजितः। अवलोकात् सर्वनाशः अश्वत्थाम द्विरायुधः। अपराधसहिष्णुश्च अश्वत्थाम सुपूजितः। अनन्तपुण्यफलदो अतृप्तोऽतिबलोऽपि च। अवलोकात् सर्ववन्द्यः अक्षीणकरुणानिधिः। अविद्यामूलनाशश्च अक्षय्यफलदायकः। आनन्दपरिपूर्णश्च आयुष्कारक एव च। आश्रितेष्टार्थवरदः आधिव्याधिहरोऽपि च। आनन्दमय आनन्दकरो आयुधधारकः। आत्मचक्राधिकारी च आत्मस्तुत्यपरायणः। आयुष्करो आनुपूर्व्यः आतायत्तजगत्त्रयः। आत्मनामजपप्रीतः आत्माधिकफलप्रदः। आदित्यसम्भवो आर्तिर्भञ्जनो आत्मरक्षकः। आपदबान्धव आनन्द रूपो आयुः प्रदोऽपि च। आकर्णपूर्ण चापश्च आत्मोद्दिष्टद्विजप्रदः। आनुकूल्यो आत्मरूप प्रतिमादानसुप्रियः। आत्मारामो आदिदेवो आपन्नार्तिविनाशनः। इन्दिरार्चितपादश्च इन्द्रभोगफलप्रदः। इन्द्रदेवस्वरूपश्च इष्टेष्टवरदायकः। इष्टापूर्तिप्रदो इन्दुमतीष्टवरदायकः। इन्दिरारमणः प्रीतः इन्द्रवंशनृपार्चितः। इहामुत्रेष्टफलदः इन्दिरारमणार्चितः। इन्द्रियो ईश्वरप्रीतः ईषणात्रयवर्जितः। उमास्वरूप उद्बोध्यः उषना उत्सवप्रियः। उमादेव्यर्चनप्रीतः उच्चस्थोच्चफलप्रदः। उरुप्रकाशो उच्चस्थ योगदः उरुपराक्रमः। ऊर्ध्वलोकादिसञ्चारी ऊर्ध्वलोकादिनायकः। ऊर्जस्वी ऊनपादश्च ऋकाराक्षरपूजितः। ऋषिप्रोक्तपुराणज्ञः ऋषिभिः परिपूजितः। ऋग्वेदवन्द्यो ऋग्रूपी ऋजुमार्गप्रवर्तकः। लुलितोद्धारको भूत भवपाशप्रभञ्जनः। लूकाररूप कोलब्धः धर्ममार्गप्रवर्तकः। एकाधिपत्यसाम्राज्यप्रदो ऐनोघनाशनः। एकपाद्येक एकोनविंशतिमासभुक्तिदः। एकोनविंशतिर्वर्ष दशो एणाङ्कपूजितः। ऐश्वर्यफलदो ऐन्द्र ऐरावत सुपूजितः। ओङ्कारजपसुप्रीतः ओङ्कारपरिपूजितः। ओङ्कारबीजो औदार्य हस्तो औन्नत्यदायकः। औदार्यगुण औदार्य शीलो औषधकारकः। करपङ्कज सन्नद्ध धनुश्च करुणानिधिः।
कालः कठिनश्चित्तश्च कालमेघसमप्रभः किरीटी कर्मकृत्कार यता कालसहोदरः कालाम्बरः काकवाहः कर्मठः काश्यपान्वयः कालचक्रप्रभेदी च कालरूपी च कारणः कार्यमूर्तिः कालभर्ताः किरीटमुकुटोज्ज्वलः कार्यकारणकालज्ञः काञ्चलाभरथान्वितः कालदष्टक्रोधरूपः करालीकृष्णकेतनः कालात्मा कालकर्ताव कृतान्तः कृष्णगोप्रियः कालाग्निरुद्ररूपश्च काश्यपात्मजसम्भवः कृष्णवर्णः यश्चैव कृष्णगोक्षीरसुप्रियः कृष्णगोघृतसुप्रीतः कृष्णगोधधिसुप्रियः कृष्णगावेकचित्तश्च कृष्णगोदानसुप्रियः कृष्णगोदत्तहृदयः कृष्णगोरक्षणप्रियः कृष्णगोग्रासचित्तस्य सर्वपीडानिवारकः कृष्णगोदानशान्तस्य सर्वशान्तफलप्रदः कृष्णगोस्नानकामस्य गङ्गास्नानफलप्रदः कृष्णगोरक्षणसद्दु सर्वाभीष्टफलप्रदः कृष्णगावप्रियश्चैव कपिलापद्युषुप्रियः कपिलाक्षीरपानस्य सोमपानफलप्रदः कपिलादानसुप्रीतः कपिलाज्यहुतप्रियः कृष्णस्य कृत्तिकान्तस्थः कृष्णगोवत्ससुप्रियः कृष्णमाल्याम्बरधरः कृष्णवर्णतनूरुहः कृष्णकेतुः कृष्णदेहः कृष्णाम्बरप्रियः क्रूरचेष्टः क्रूरभावः क्रूरदष्ट्रः कुरूपी च कमलापतिसंक्षेभ्यः कमलो वपूजितः कामितार्थप्रदः कामधेनु पूजनस्सुप्रियः कामधेनुसमाराध्यः कृपायुषविवर्धनः कामधेनु वैकचित्तश्च कृपराजसुपूजितः कामदोग्धा च क्रुद्धश्च कुरुवंशसुपूजितः कृष्णाङ्गमहिषीदोग्धा कृष्णेन कृतपूजनः कृष्णाङ्गमहिषीदानप्रियः कोणस्थ एव च कृष्णाङ्गमहिषीदानलोलुपः कामपूजितः क्रूरावलोकनात् सर्वनाशः कृष्णाङ्गदप्रियः खद्योतः खण्डनः खङ्गधरः खेचरपूजितः खरान्सुक्तनयश्चैव खगानां पतिवाहनः गोसेवासक्तहृदयः गोचरस्थानदोषहृत् गृहराश्याधिपस्यैव गृहराजमहाबलः गृध्रिवाहो गृहपतिः गोचरो गानलोलुपः घोरो घर्मो घनतमो धर्मी घनकृपान्वितः घननीलाम्बरधरो डादिवर्णसुसंज्ञितः चक्रवर्तिसमाराध्यः चन्द्रमत्या समर्चितः चन्द्रमत्यार्तिहारी च चराचरसुखप्रदः चतुर्भुजश्चापहस्तः चराचरहितप्रतः छायापुत्रः छत्रधरः छायादेवी सुतस्तथा जयप्रदो जगन्नीलो जपतां सर्वसिद्धिदः जपविध्वस्तविमुखो जम्भारी परिपूजितः जम्भारिवन्दो जयदो जगज्जनमनोहरः जगत्प्रकुपितो जगत्त्राणपरायणः जयो जयप्रदश्चैव जगदानन्दकारकः ज्योतिश्च ज्योतिषां श्रेष्ठो ज्योतिषशास्त्रप्रवर्तकः झर्झरीकृतदेहश्च झल्लरीवाद्यसुप्रियः ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः ज्ञानप्रबोधकश्चैव ज्ञानदृष्ट्यावलोकितः टङ्किताखिललोकस्य टङ्कितेन स्मरोरभिः टङ्कारकारकश्चैव टिङ्कृतो टाम्भदप्रियः ठकारमय सर्वस्व ठकारकृतपूजितः डक्कावाद्यप्रीतिकरः डमडुमरुकप्रियः डम्भरप्रभवो डम्भः डक्कानादप्रियङ्करः डाकिनी शाकिनीभूत सर्वोपद्रवकारकः डाकिनी शाकिनीभूत सर्वोपद्रवनाशकः ढकाररूपो ढाम्बिको णकारज सुप्रियः णकारमय मंत्रार्थः णकारैकशिरोमणिः णकारवचनानन्दः णकारकरुणामयः णकारमयः सर्वस्वः णकारैकपरायणः तर्जनी घृतमुद्रश्च तपसां फलदायकः त्रिविक्रममनुश्चैव त्रयीमयवपुर्धरः तपस्वी तपसा दग्ध देहः ताम्राधरस्तथा त्रिकाल वेदितव्यश्च त्रिकालमतितोषितः
तुलोच्चयः त्रासकरः तिलतैलप्रियस्तथा तैलान्नसन्तुष्टमनाः तिलदानप्रियस्तथा। श्रीशनिसहस्रनामस्तोत्रम् विनियोगः। ॐ अस्य श्रीशनिसहस्रनामस्तोत्रमन्त्रस्य कश्यप ऋषिः अनुष्टुप्छन्दः शनैश्चरो देवता शङ्बीजं नम शक्तिः मम कीलकं शनिप्रसादात् सिद्ध्यर्थे जपे विनियोगः। न्यासः शनिश्चराय अंगुष्ठाभ्यां नमः मंदगतये तर्जनीभ्यां नमः अधोक्षजाय मध्यमाभ्यां नमः सौरये अनामिकाभ्यां नमः शुष्कोदराय कनिष्ठिकाभ्यां नमः छायात्मजाय करतलकरपृष्ठाभ्यां नमः शनैश्चराय हृदयाय नमः मंदगते शिरसे स्वाहा अधोक्षजाय शिखायै वोसट् सौरये कवचाय हुं शुष्कोदराय नेत्रत्राय वोषट् छायात्मजाय अस्त्राय फट् भूर्भुवस्सुरवरोमिति दिग्बन्धः। ध्यानम्। चपासनो गृध्रधरस्तु नीलः प्रत्यङ्मुखः काश्यपगोत्रजातः सशूलचापेषु गदाधरो व्यात् सौराष्ट्रदेशप्रभश्च शौरिः नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च केयूरहाराद्दिविभूषिताङ्ग सदास्तु मे मन्दगतिः। ॐ अमिताभाष्यगहरः अशेषदुरितापः अघोररूपोऽतिदीर्घकायो शेषभयानकः अनन्तो अन्नदाता चाश्वत्थमूलजपप्रियः अतिसम्पत्प्रदो मोघः अत्यंस्तुत्या प्रकोपितः अपराजितो अद्वितीयः अतितेजो अभयप्रदः अष्टमस्तो जननिभः अखिलात्मार्कनन्दनः अतिदारुण अक्षोभ्यः अप्सरोभिः प्रपूजितः अभीष्टफलदोरिष्ट मथनो अमरपूजितः अनुग्राह्यो अप्रमेय पराक्रमविभीषणः असाध्ययोगो अखिल दोषघ्नः अपराकृतः अप्रमेयोतिसुखदः अमराधिपूजितः अवलोकात् सर्वनाशः अश्वत्थाम द्विरायुधः अपराधसहिष्णुश्च अश्वत्थाम सुपूजितः अनन्तपुण्यफलदो अतृप्तोतिबलोऽपि च अवलोकात् सर्ववन्द्यः अक्षीणकरुणानिधिः अविद्यामूलनाशश्च अक्षय्यफलदायकः आनन्दपरिपूर्णश्च आयुष्कारक एव च आश्रितेष्टार्थवरदः आधिव्याधिहरोऽपि च आनन्दमय आनन्दकरो आयुधधारकः आत्मचक्राधिकारी च आत्मस्तुत्यपरायणः आयुष्करो आनुपूर्व्यः आतायत्तजगत्त्रयः आत्मनामजपप्रीतः आत्माधिकफलप्रदः आदित्यसम्भवो आर्तिर्भञ्जनो आत्मरक्षकः आपदबान्धव आनन्द रूपो आयुः प्रदोऽपि च आकर्णपूर्ण चापश्च आत्मोद्दिष्टद्विजप्रदः आनुकूल्यो आत्मरूप प्रतिमादानसुप्रियः आत्मारामो आदिदेवो आपन्नार्तिविनाशनः इन्दिरार्चितपादश्च इन्द्रभोगफलप्रदः इन्द्रदेवस्वरूपश्च इष्टेष्टवरदायकः इष्टापूर्तिप्रदो इन्दुमतीष्टवरदायकः इन्दिरारमणः प्रीतः इन्द्रवंशनृपार्चितः इहामुत्रेष्टफलदः इन्दिरारमणार्चितः इन्द्रियो ईश्वरप्रीतः ईषणात्रयवर्जितः उमास्वरूप उद्बोध्यः उषना उत्सवप्रियः उमादेव्यर्चनप्रीतः उच्चस्थोच्चफलप्रदः उरुप्रकाशो उच्चस्थ योगदः उरुपराक्रमः ऊर्ध्वलोकादिसञ्चारी ऊर्ध्वलोकादिनायकः ऊर्जस्वी ऊनपादश्च ऋकाराक्षरपूजितः
ऋषिप्रोक्तपुराणज्ञः ऋषिभिः परिपूजितः ऋग्वेदवन्द्यो ऋग्रूपी ऋजुमार्गप्रवर्तकः लुलितोद्धारको भूत भवपाशप्रभञ्जनः लूकाररूप को लब्ध धर्ममार्गप्रवर्तकः एकाधिपत्यसाम्राज्यप्रदो ऐनोघनाशनः एकपाद्येक एकोनविंशतिमासभुक्तिदः एकोनविंशतिर्वर्ष दशो एणाङ्कपूजितः ऐश्वर्यफलदो ऐन्द्र ऐरावत सुपूजितः ओंकार जप सुप्रीतः ओंकार परिपूजितः ओंकार बीजो औदार्य हस्तो औन्नत्यदायकः औदार्य गुण औदार्य शीलो औषधकारकः कर पंकज सन्नद्ध धनुश्च करुणानिधिः कालः कठिनश्चित्तश्च कालमेघसमप्रभः क्रीटी कर्मकृत्कार यता कालसहोदरः कालाम्बरः काकवाहः कर्मठः काश्यपान्वयः कालचक्रप्रभेदी च कालरूपी च कारणः कार्यमूर्तिः कालभर्ताः किरीटमुकुटोज्ज्वलः कार्यकारणकालज्ञः काञ्चलाभरथान्वितः कालदष्टक्रोधरूपः करालीकृष्णकेतनः कालात्मा कालकर्ताव कृतान्तः कृष्णगोप्रियः कालाग्निरुद्ररूपश्च काश्यपात्मजसम्भवः कृष्णवर्णहयश्चैव कृष्णगोक्षीरसुप्रियः कृष्णगोघृतसुप्रीतः कृष्णगोधधिसुप्रियः कृष्णगावैकचित्तश्च कृष्णगोदानसुप्रियः कृष्णगोदत्तहृदयः कृष्णगोरक्षणप्रियः कृष्णगोग्रासचित्तस्य सर्वपीडानिवारकः कृष्णगोदानशान्तस्य सर्वशान्तफलप्रदः कृष्णगोस्नानकामस्य गङ्गास्नानफलप्रदः कृष्णगोरक्षणसद्दु सर्वाभीष्टफलप्रदः कृष्णगावप्रियश्चैव कपिलापद्युषुप्रियः कपिलाक्षीरपानस्य सोमपानफलप्रदः कपिलादानसुप्रीतः कपिलाज्यहुतप्रियः कृष्णस्य कृत्तिकान्तस्थः कृष्णगोवत्ससुप्रियः कृष्णमाल्याम्बरधरः कृष्णवर्णतनूरुहः कृष्णकेतुः कृष्णदेहः कृष्णाम्बरप्रियः क्रूरचेष्टः क्रूरभाव क्रूरदष्ट्रः कुरूपी च कमलापतिसंक्षेभ्यः कमलो वपूजितः कामितार्थप्रदः कामधेनु पूजनस्सुप्रियः कामधेनुसमाराध्यः कृपायुषविवर्धनः कामधेनु वैकचित्तश्च कृपराजसुपूजितः कामदोग्धा च क्रुद्धश्च कुरुवंशसुपूजितः कृष्णाङ्गमहिषीदोग्धा कृष्णेन कृतपूजनः कृष्णाङ्गमहिषीदानप्रियः कोणस्थ एव च कृष्णाङ्गमहिषीदानलोलुपः कामपूजितः क्रूरावलोकनात् सर्वनाशः कृष्णाङ्गदप्रियः खद्योतः खण्डनः खङ्गधरः खेचरपूजितः खरान्सुक्तनयश्चैव खगानां पतिवाहनः गोसेवासक्तहृदयः गोचरस्थानदोषहृत् गृहराश्याधिपस्यैव गृहराजमहाबलः गृध्रिवाहो गृहपतिः गोचरो गानलोलुपः घोरो घर्मो घनतमो धर्मी घनकृपान्वितः घननीलाम्बरधरो डादिवर्णसुसंज्ञितः चक्रवर्तिसमाराध्यः चन्द्रमत्या समर्चितः चन्द्रमत्यार्तिहारी च चराचरसुखप्रदः चतुर्भुजश्चापहस्तः चराचरहितप्रतः छायापुत्रः छत्रधरः छायादेवी सुतस्तथा जयप्रदो जगन्नीलो जपतां सर्वसिद्धिदः जपविध्वस्तविमुखो जम्भारी परिपूजितः जम्भारिवन्दो जयदो जगज्जनमनोहरः जगत्प्रकुपितो जगत्त्राणपरायणः जयो जयप्रदश्चैव जगदानन्दकारकः ज्योतिश्च ज्योतिषां श्रेष्ठो ज्योतिषशास्त्रप्रवर्तकः झर्झरीकृतदेहश्च झल्लरीवाद्यसुप्रियः ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः ज्ञानप्रबोधकश्चैव ज्ञानदृष्ट्यावलोकितः टङ्किताखिललोकस्य टङ्कितेन स्मरोरभिः टङ्कारकारकश्चैव टिङ्कृतो टाम्भदप्रियः
ठकारमय सर्वस्व ठकारकृतपूजितः डक्कावाद्यप्रीतिकरः डमडुमरुकप्रियः डम्भरप्रभवो डम्भः डक्कानादप्रियङ्करः डाकिनी शाकिनीभूत सर्वोपद्रवकारकः डाकिनी शाकिनीभूत सर्वोपद्रवनाशकः ढकाररूपो ढाम्बिको णकारज सुप्रियः णकारमय मंत्रार्थः णकारैकशिरोमणिः णकारवचनानन्दः णकारकरुणामयः णकारमयः सर्वस्वः णकारैकपरायणः तर्जनी घृतमुद्रश्च तपसां फलदायकः त्रिविक्रममनुश्चैव त्रयीमयवपुर्धरः तपस्वी तपसा दग्ध देहः ताम्राधरस्तथा त्रिकाल वेदितव्यश्च त्रिकालमतितोषितः तुलोच्चयः त्रासकरः तिलतैलप्रियस्तथा तैलान्नसन्तुष्टमनाः तिलदानप्रियस्तथा।